भविष्यपुराणम् उत्तरपर्व षट्चत्वारिंशोऽध्यायः। कुक्कुटमर्कटिव्रत माहात्म्यवर्णनम्। श्रीकृष्ण उवाच। लोमशो नाम विप्रर्षेर्मथुरायां गतः पुरा सोऽर्चितो वसुदेवेन देवक्या च युधिष्ठिर उपविष्ट कथा पुण्याः कथयित्वा मनोहराः ततः कथयितुं भूयः कथामेतां प्रचक्रमे। कंसेहते मृता पुत्राः पुत्रा जाता पुनः पुनः मृतवत्सा देवकी त्वं पुत्रदुःखेन दुःखिता। यथा चन्द्रमुखी दीप्तेर्बभूव मृतपुत्रिका पश्चाच्चीर्णव्रता सैव बभूवक्षतवत्सका। त्वमेव देवकी तथा भविष्यसि न संशयः। देवकी उवाच। का सा चन्द्रमुखी ब्रह्मन् बभूव बहुपुत्रिका चरितं किं व्रतवरं बहु सन्ततिकारकं सतां सदर्थकरणं सौभाग्यारोग्यवर्धनम्। लोमश उवाच। अयोध्यायां पुरा राजा नहुषो नाम विश्रुतः तस्य राज्ञो महादेवी नाम्ना चन्द्रमुखी पुरा। पुरोहितस्य तस्यैव पत्न्यासीन् मानमाणिका तयोरासीत् दृढा प्रीतिः स्पृहणीया परस्परम्। अथापि तेऽपि मित्रिण्यो स्नानार्थं सरयूजले प्राप्ताश्च तत्रैव बह्व्यश्च नगराङ्गणाः। स्नात्वा तो मण्डलचक्रुः स्वपतेर्व्यक्तरूपिणः लेखयित्वा शिवं शान्तम् उमया सह शङ्करम्। गन्धपुष्पाक्षतैर्भक्त्या पूजयित्वा यथाविधि प्रणम्य गन्तुकामास्ताः पृष्टास्ताभ्यां नरस्त्रियः। तावोचो शङ्करोऽस्माभिः पार्वत्या सह पूजितः स्वर्णसूत्रमयस्तन्तुः शिवायात्मा निवेदितः। धारामयमिदं तावत् यावत् प्राणावधारणम् तासां तु वचनं श्रुत्वा मित्रिण्यौ तेऽपि भारत। तस्यैव समयं तत्र बुद्ध्वा दोर्भ्यां तु दोरकैः ततस्ता स्वगृहान् जग्मुः स्वसखीभिः समावृताः। कालेन महता यातं तस्य वै तद्व्रतं नृप चन्द्रवत्या प्रमत्ताया विस्मृतः स तु दोरकः। मृतकैश्चेत् अहोरात्रिः सा बभूव प्लवङ्गमी माणी च कुक्कुटी जाता प्रायः सन्निकटञ्चरे। तथैव जाते मित्रिण्यो पूर्वजाति स्मरे तथा सम्भूय भूपसमयं प्राग्भूतं चक्रतु पुनः। तद्दिने तत्र सम्प्राप्ते पुनः काले न ते मृते तत्रैव मात्रके देशे जाते गोकुलसंयुते। राज्ञो जाया बभूवाथ पृथ्वीनाथस्य वा पुनः। ईश्वरी नाम विख्याता राज्ञी राजेन्द्रवल्लभा।
अग्निमीला द्विजस्याभूत् भार्याभूषणनामिका पुरोहितस्य कालेन कुक्कुटी बहुपुत्रिणी जातिस्मरा पद्महस्ता अष्टपुत्रा मृतप्रजा पुनर्निरन्तरा प्रीतेर्बभूव तत्तयोर्नृप तत्रेश्वरी पुत्रमेकं प्रसूता चैव रोगिणं नववर्षस्तु पञ्चत्वम् अगात्स च युधिष्ठिर ततस्तां भूषणां द्रष्टुम् अथैषा पुत्रदुःखिता सखी भावात् अतिस्नेहात् सर्वपुत्रसमन्विता अमुक्ताभरणा नित्यं स्वभावेनैव भूषिता तां दृष्ट्वा पुत्रीनीं भव्यां प्रजज्वालेश्वरीरुषा ततो गृहं प्रेष्य च तां सखीं वै तीव्रमत्सरा चिन्तयामास स रात्र्यां तस्या पुत्रवधं प्रति हताश्च तत्पुत्रा पुनर्जीवन्त्यनामयाः कदाचित् आहूय सखीं भूषणां पुरतस्थिताम् ईश्वरी प्राह किमिदं सखि पुण्यं त्वया कृतम् येन ते निहता पुत्राः पुनर्जीवन्ति नो भयम् बहुपुत्रा जीववत्सा अमुक्ताभरणा कथम् शोभसेभ्यधिकं भद्रे विद्युत्सौदामिनी वही भूषणोवाच भद्रे भाद्रपदे मासी सप्तम्यां सलीलाशये स्नात्वा शिवमण्डलके लेखयित्वा सहाम्बिकम् भक्त्या सम्पूज्य समयं कुर्याद् बद्ध्वा करे गुणं यावज्जीवं मया तावत् शिवस्यात्मा निवेदितः इत्येवं समयं कृत्वा ततः प्रभृति दोरकम् स्वर्णरौप्यमयं वापि करशाक्कासु धारयेत् मण्डकं वेष्टिकां दद्यात् श्वश्रुपक्षे द्विजेतु वा स्वयं च तान भोक्तव्या व्रतभङ्गभयात् सखी परितो मुद्रिकारौप्य सौवर्णीं च युधिष्ठिर ताम्रपात्रोपरिस्थाप्य ब्राह्मणाय निवेदयेत् सोहालकाणिकां सारं दद्याद्भुञ्जीत च स्वयं मण्डलं सद्मवित्तं च शिवं शक्तिसमन्वितम् सम्पूज्य सखी दुष्प्राप्यं त्रैलोक्येऽपि न विद्यते तदेवं समयपूर्वं त्वया सह मया कृतः स मया पालितो भक्त्या ततोऽहं सुस्थिता सखी त्वया स भग्नसमयो दर्पात्यक्तशरीरयोः तेन सन्तति विच्छिन्ना राज्येऽपि सती दुःखिता एष प्रभावकथितो व्रतस्यास्य मया तव अर्धं तव प्रदास्यामि तस्य धर्मस्य सुव्रते सखी भावात् प्रतिचत्वं नात्र कार्यविचारणा इत्युक्त्वा प्रतिजग्राह व्रतदानफलं ततः बभूव सुप्रजा साध्वी मोक्षं प्राप्य सुरेश्वरी व्रतस्यास्य प्रभावेण सपुत्रा त्वं च देवकी भविष्यसि त्रिलोकेशं पुत्रं च जनयिष्यसि
इत्येवं कथयित्वास्यै लोमशो मुनिपुङ्गवः जगाम नभसा पार्थ मयाप्येतत्तवोदितम् एच्चरिष्यन्ति मनुजा व्रतमेतत् युधिष्ठिर कुकवाक्कुप्रसङ्गाख्यं देवक्या चरितं शुभम् तेषां सन्तति विच्छेदो न कदाचित् भविष्यति स्त्रियश्च याश्चरिष्यन्ति व्रतमेतत् सुतप्रदम् मर्त्यलोके सुखं स्थित्वा यास्यन्ति शिवमन्दिरम् यः कुक्कुटे व्रतवरं प्लवगी समेतं चक्रे चराचरगुरुं हृदये निधाय तद्व्याकरोति कलुषौघविघातरक्षां सा स्त्री युवां भवति शोभनगीतवत्स सा स्त्री युवां भवति शोभनगीतवत्स इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे कुक्कुटी-मर्कटी व्रतवर्णनं नाम षट्चत्वारिंशोऽध्यायः।